ॐ वासुकये स्वाहा इदं वासुकये। ॐ तक्षकाय स्वाहा इदं तक्षकाय।你属哪个？ ॐ कर्कोटकाय स्वाहा इदं कर्कोटकाय। ॐ कुलिकाय स्वाहा इदं कुलिकाय। ॐ शङ्खाय स्वाहा इदं शङ्खाय। ॐ पद्माय स्वाहा इदं पद्माय। ॐ महापद्माय स्वाहा इदं महापद्माय। पद्मिन्यादिनागपत्नीभ्यः स्वाहा इदं पद्मिन्यादिनागपत्नीभ्यः। ତା ମଝିଆ ମଝି ପୁରୀ ଆଉ ଟିକେ ଆସ, ପକେଇ ଆଉ ଟିକେ ଆଗକୁ ଯାଅ। ॐ पय पृथिव्यां पयसधि च पयदिवन्तरिक्षे पयोदाः पयसति प्रतिसहन्तमयहं। पृथिव्यां पयसधि च पयदिवन्तरिक्षे पयोदाः पयसति प्रतिसहन्तमयहम्। ॐ आपहिष्ठामरुस्थानदहातनमहिरणाचकिरुषुरसु। ॐ तेजोसि शुक्रमसि मृतमसि धामासमनधर्षतवयः जन्म। ॐ वास्तुभूतकृतनाथस्मसन्नमो प्रतितनसन्दभवन्ति प्रदेशं ततो स्वदेशबुढायतु। वसुदेहमग्रभाषस्य परिसायिनि पदार्थं देहि मे स्थानं ग्रहणार्घं धरते वास्तुपुरुषाय धरतृदिवेशरक्षितकं स्वाहा। ग्रहणार्घं धरते वास्तुपुरुषाय धरतृदिवेशरक्षितकं स्वाहा। स्थानं ग्रहणार्घं धरते वास्तुपुरुषाय धरतृदिवेशरक्षितकं। ଆରେ ଆଉ ଗୋଟେ ପଇଡ଼ ହାଣିଛୁ। ହଁ, ପଟେଇ ବନ ଦୋଷ ନାହିଁ। अनन्ताद्यष्टकुलनागसहिताय नागपत्नीसहिताय धरतृदिवेशर्घदकं स्वाहा। ପୁରୁଣା ବସ୍ତା ଟିକେ ପାଣି ଗଲ। महेन्द्रभनुगोत्रैः अभिनवसपुत्रस्मै पूर्वतत्र देवसमतस्य सुन्दरपत्न्यः सावित्रीनान्दस्य स्मरज्येष्ठकुमारस्य प्रकाशदेवसर्वणास्मन्कनिष्ठपुत्रस्य तत्सुतमस्तत्रजातवाकृतं श्रीभगवद्वासुदेवसर्वं परिपूर्णमस्तस्थितमस्तु शुभं भवन्तु सर्वस्य शुभानि भवन्तु। ज्ञातदेवगणाथ पूजमादाय पार्थिवेष्टभूकृतन्नाय पुनराङ्गमनाच घटराजदेवताभिषु गच्छ। ॐ भूर्भुवः स्वः आवाहितदेवदभिगणेभ्यः सुस्थानं गच्छ। ब्रह्माग्नेषु स्थानं गच्छ। नमस्कार कर गच्छ गच्छ षष्ठस्थानं परमेश्वरः यजमानहितार्थाय पुनराङ्गमनाय च अग्नयन्तरिक्ष गच्छ स्वाहा। अग्नये हुतासन गच्छ स्वाहा। अग्नये वैश्वानर गच्छ स्वाहा। अग्नये समुद्र गच्छ स्वाहा। अग्नये समुद्रं गच्छ। पृथिवी शीतला भव। ଏଇ ପୃଥିବୀ ଶୀତଳା କେମିତି କଲେ ଦେଖିଲଟି?